अस्य श्री अङ्गारककवचस्तोत्रमहामन्त्रस्य विरूपाक्षऋषिः अनुष्टुप्छन्दः अङ्गारको देवता अं बीजं गं शक्तिः रं कीलकं मम अङ्गारकग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् नमाम्यङ्गारकं देवं रक्ताङ्गं वरभूषणं जानुस्तं वामहस्ताभ्यां चापेषु वरपाणिनं चतुर्भुजं मेषवाहं वरदं वसुधाप्रियं शक्तिशूलगदा खड्गं ज्वालपुञ्जोर्ध्वकेशकं मेरुं प्रदक्षिणं कृत्वा सर्वदेवात्मसिद्धिदम्। अथ अङ्गारककवचम्। अङ्गारकः शिरो रक्षे मुखं वैधरणीसुतः कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा चतुर्भुजो मे हृदयं कुक्षिरोगापहारकः कटिं मे भूमिजः पातु ऊरू पातु गदाधरः जानुजङ्घे कुजः पातु पादौ भौमः सदा मम सर्वाणि यानि चाङ्गानि रक्षेन्मे मेषवाहनः। फलश्रुतिः यैदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नॄणां सर्वसौभाग्यवर्धनं ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः। स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः रक्तगन्धाक्षतैः पुष्पैः धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गले हानि सर्वदा ब्राह्मणान् भोजयेत् पश्चात् चतुरो द्वादशाधवा अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमं व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि तेषां शस्त्राण्युत्फलानि वह्निश्चाश्चन्द्रशीतलः न चैनं यदयन्त्यस्मान् मृगपक्षिगजादयः महान्थमसे प्राप्रे मार्ताण्डस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै इति श्री अङ्गारककवचम्।